सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। पञ्चमः श्लोकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्ु असौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात्। पदच्छेदः। तत्र असौ त्रिगुणात्मकः अपि च महान् सत्त्वप्रधानः स्वयं जीवे अस्मिन् खलु निर्विकल्पम् अहम् इति उद्बोधनिष्पादकः चक्रे अस्मिन् सविकल्पबोधकम् अहन्तत्वं महान् खलु असौ सम्पुष्टं त्रिगुणैः तमोति बहुलं विष्णो भवत्प्रेरणात्। अन्वयः। तत्र असौ च महान् त्रिगुणात्मकः अपि सत्त्वप्रधानः अस्मिन् जीवे स्वयं निर्विकल्पम् अहम् इति उद्बोधनिष्पादकः खलु। हे विष्णो, असौ महान् खलु भवत्प्रेरणात् अस्मिन् त्रिगुणैः सम्पुष्टं तमोति बहुलं सविकल्पबोधकम् अहन्तत्वं चक्रे। कालादि प्रतिबोधिता भवता संचोदिता च सा माया बुद्धितत्त्वम् असृजत् यः असौ महान् उच्यते इति वयं ज्ञातवन्तः। एवं महतः महत्तत्त्वस्य सृष्टिम् उक्त्वा अनन्तरं महतः स्वरूपम् आह। तत्र मायाकार्येषु असौ च अयं च महान् महत्तत्त्वं त्रिगुणात्मकः अपि त्रयः गुणाः आत्मा स्वरूपं यस्य सः त्रिगुणात्मकः सत्त्वरजस्तमो रूपगुणस्वरूपः मायातः जातः खलु महान्। मायायां त्रिगुणाः सन्ति। प्रलयकाले त्रयाणां गुणानां साम्यावस्था आसीत्। प्रलय अवसाने यदा मायायां क्षोभः भवति तदा त्रिगुणानां साम्यं नश्यति, विषमावस्था दृश्यते। माया कारणम् अस्ति। मायायाः कार्यमस्ति महान् अथवा महत्तत्त्वम्। कारणे यदस्ति तद् कार्येऽपि दृश्यते। जनन्याः गुणाः पुत्रे अपि दृश्यन्ते। तथा एवं त्रिगुणात्मिकायाः मायायाः जातः महानपि त्रिगुणात्मकः भवति। गुणत्रययुक्तः चेदपि अपि शब्दः अयम् आपाततः विरोधं सूचयितुम्। महान् त्रिगुणात्मकः अपि सत्त्वप्रधानः सत्त्वं प्रधानं यस्य सः सत्त्वगुणप्रधानः सन् प्रकाशबहुलत्वात् सत्त्वगुणाधिक्यः सन् अस्मिन् जीवे जीवात्मनि जीवानां बाहुल्येऽपि समष्ट्या एकवचनप्रयोगः। यथा वृक्षाणां समष्टिः वनम् इत्युच्यते तथा वने वृक्षाणां बाहुल्यम् अस्ति चेदपि वनमिति एकवचने प्रयोगः। एवं समष्ट्यात्मके अस्मिन् जीवे जीवात्मनि सङ्घीभूतः समस्तः जीवः तस्मिन् जीवानां समष्टिः एकः महान् जीवः तस्मिन् अस्मिन् जीवे स्वयं निर्विकल्पं यथा भवति तथा विकल्परहितं निर्गतः विकल्पः यस्मात् तत् निर्विकल्पम्। अर्थात्
मनुष्यत्वादि विशेषणरहितं यथा भवति तथा महान् अहं मनुष्यः अहं ब्राह्मणः अहं क्षत्रियः अहं स्थूलः अहं कृशः इत्यादि नाम रूप विशेषण रहितः सन् निर्विकल्पम् अहम् इति ज्ञानस्य कारणं भवति। निर्विकल्पम् इति पदम् अग्रे उद्बोध निष्पादकः इत्यत्र निष्पत्तिरूप क्रियाविशेषणम् इति अवगन्तव्यम्। निर्विकल्पं यथा भवति तथा अहम् इत्येवं रूपस्य अहम् इत्येवं प्रकारेण स्थितस्य उद्बोधनिष्पादकः खलु। उद्बोधस्य निष्पादकः उद्बोधः ज्ञानं निष्पादकः कारणम् अहम् इति ज्ञानस्य कारणम्। निर्विकल्पं यथा भवति तथा अहम् इत्येवं रूपस्य ज्ञानस्य निष्पत्तेः कारणं भवति महान् खलु। खलु इति प्रसिद्धौ। असौ च महान् त्रिगुणात्मकः अपि सत्त्वप्रधानः सन् अस्मिन् जीवे स्वयं निर्विकल्पम् अहमिति उद्बोधनिष्पादकः खलु। असौ पूर्वोक्तः महान् खलु महत्तत्त्वं खलु। हे विष्णो असौ महान् खलु भवत्प्रेरणात् अस्मिन् जीवे त्रिगुणैः सम्पुष्टं तमोतिबहुलं सविकल्पबोधकम् अहन्तत्त्वं चक्रे। महान् पुनः अहन्तत्त्वं चक्रे। कीदृशम् अहन्तत्त्वं चक्रे? तमोतिबहुलं सविकल्पबोधकम् अहन्तत्त्वं चक्रे त्रिगुणैः सम्पुष्टं च। भवत्प्रेरणात् भवतः प्रेरणात् भगवतः विष्णोः इच्छया भगवदिच्छायाः सर्वं प्रति कारणत्वात् इति भावः। भवानेव महान्तं महत्तत्त्वम् अधिष्ठाय तं प्रेरितवान्। अतः खलु असौ महान् अहन्तत्त्वं चक्रे इति भावः। अहन्तत्त्वस्य स्वरूपं प्रतिपादयति। कीदृशम् अहन्तत्त्वं सृष्टवान्? पश्यामः। अस्मिन् जीवे जीवात्मनि त्रिगुणैः सम्पुष्टं सत्त्वादिभिः सत्त्वरजस्तमोभिः त्रिगुणैः सम्पुष्टं सम्यक् पुष्टिम् आपन्नं पुष्टिम् उपगतं त्रिगुणात्मकं तथापि तमोतिबहुलम् अतिशयेन तमः प्रधानम् अतितरां तमः प्रधानम् सविकल्पबोधकम् सविकल्पस्य बोधकं मनुष्यः इत्यादि सविकल्पक ज्ञान निष्पादकं मनुष्यत्वादि विशेष बोध जनकं विशेषण ज्ञान जनकम् अहंकारम्। अहं मनुष्यः अहं स्थूलः अहं सुन्दरः अहम् उन्नतः इत्येवं विशेष बोध जनकम् अहन्तत्त्वम् अहंकारं चक्रे कृतवान् सृष्टवान्। डुकृञ्करणे कर्तरि लिट्लकारे आत्मनेपदम् प्रथमपुरुष एकवचने चक्रे चक्रे चक्राते चक्रिरे। तो महान् कीदृशम् अहन्तत्त्वं कृतवान्? त्रिगुणैः सम्पुष्टं तमोतिबहुलं सविकल्पबोधकम् अहन्तत्त्वं चक्रे। श्रीमद्भागवते तृतीये स्कन्धे पञ्चमे अध्याये उच्यते महत्तत्त्वात् विकुर्वाणात् अहन्तत्त्वं व्यजायत इति। विकुर्वाणात् विकारं प्राप्तात् महत्तत्त्वात् अहन्तत्त्वं व्यजायत। मायाकार्येषु वर्णितं महत्तत्त्वं यद्यपि सत्त्वरजस्तमो रूप त्रिगुणात्मकं तथापि सत्त्वप्राधान्यात् अस्मिन् जीवे स्वयं मनुष्यत्वादि विशेषणरहितं केवलम् अहमित्येवं रूपस्य
निर्विकल्पकज्ञानस्य निष्पत्तेः कारणं भवति। पुनः असौ महानेव भगवतः विष्णोः प्रेरणात् अस्मिन् जीवे यद्यपि सत्त्वरजस्तमोभिः सम्यक् पुष्टिम् आपन्नं तथापि तमोगुणस्य आधिक्यात् मनुष्यत्वादिविशेषणांशसहितं सविकल्पबोधकजनकम् अहन्तत्वं कृतवान् इति सारः। कालादि प्रतिबोधिता भवता संचोदिता माया आदौ बुद्धितत्वं सृष्टवती। बुद्धितत्वमेव महान् अथवा महत्तत्वम् इति कथ्यते। तत् त्रिगुणात्मकं महत्तत्वं सत्त्वगुणप्रधानः सन् निर्विकल्पम् अहम्बोधम् असृजत्। पुनः असौ महत्तत्वमेव तमोगुणप्रधानः सन् सविकल्पबोधजनकम् अहङ्कारम् असृजत्। श्लोकं पठामः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्वं महान् खलु असौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।